श्रीगुरुभ्यो नमः। हरिः गणानां गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः शृण्वन्नोतिभिः सीदसाधनं प्रणो देवी सरस्वती वाचेभिर्वाजिनीवती धीनामभित्रयवतो गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम्। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वं नारायणगं हरिं विश्वमेवेदं पुरुषत्तद्विश्वोपजीवते पदिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवमच्युतं नारायणं महात्म्यं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तत्त्वं नारायणः परः नारायणपरोऽध्यात्मानं नारायणः परः यस्य किञ्चित् जगत्सर्वं दृश्यते श्रूयते वा अन्तर्बहिस्ततत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेन्तं विश्वशम्भुवं पद्मकोशप्रतीकाशकं हृदयं चाप्यथोमुखम् अधो निष्ट्याविधस्यान्तेनाभ्यामुपरि तिष्ठते ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगुं शिलाविस्तुलं बत्याकोशसन्निभं तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्थिर्विश्वतोमुखः सोऽग्रभग्विभजन्तिश्चन्नाहारमजरकविः तिर्यगोर्तमधस्याहीरश्मयस्तस्य सन्तता वृन्दावयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अन्योर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे भवाश्वरः नीवारशूकवत्कन्वे वेदाभास्वत्यणूपमा अस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिव स हरि सेन्द्रस्वोक्षर परमेश्वराढ हृदं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ सहस्रशीर्षा पुरुषः सहस्राच्च सहस्रपात् स भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् उदामृतध्वस्येषानः यदन्नेनातिरोहति एतावाणस्य महिमा अध्यायाश्च पुरुषः आदो अस्य विश्वाभूतानि कृपादस्यामृतं दिवे कृपाधूर्तोदयेत् पुरुषः आदो अस्येहात् भवात् पुनः ततो विश्वं व्यक्रामत् आसनानशनेभिः अस्माद्भिराडजायत विराजो अधिपूरुषः तदातो अत्यरिष्ठः पश्चात् भूमिमधो पुरः तत्पुरुषेण हविषा देवायज्ञमदन्वदः वदन्तो अस्यासेदाज्ञम् एष्मयत्मः सप्तास्यासन्वरितयः त्रिस्सप्तक्तमिदकृताः देवायत्यज्ञन्तन्वानाः अपत्नन् पुरुषं वशुम् सम्यक्यं बर्हिषे प्रोक्षन् पुरुषं जातमकृतः तेन देवा अयसन्त साध्यार्षयश्च ये तस्माद्ज्ञात् सर्वोदः सम्प्रतं बृहदाज्यम् पशोविस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्यांश्च ये
अस्मादिज्ञात् सर्वोदः ऋचः सामानि जग्भिरे छन्दागुं चिदग्भिरे तस्माद् यदस्तस्मादायत तस्मादस्मा अजायन्त ये केशो भयादतः यावोह जग्भिरे तस्माद् तस्माद् अजामयः यत्पुरुषं यदुः कथिताप्यकल्पयन् मुखं किमस्य कौ बाहु का ऊरुपादा उच्चयते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य हित्वैश्च अभ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादीन्द्रस्याग्निश्च प्राणात् वायुरजायत नाभ्याम् आसीदन्तरिक्षम् शेष्णोऽभ्यौ समवर्तत अभ्यां भूमिर्दिशस्तोत्राद् तथा लोकागं न कल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः रामाणि हित्वा विदग्नेदास्ते दाता पुरस्ताद्भुदाजहार चक्रप्रविद्वान् परिसच्चतस्रजः तमेवं विद्वान्नमृत इह भवति अन्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनागं महिमानः सचन्त यत्र पूर्वे साध्या सन्ति देवाः ओम नमो नारायणाय ओम नभ्यः सम्भूतपृथिवे रथाच्च विश्वकर्मणः समवर्तधाति तस्य त्वष्टा विदधूभमेधि तत्पुरुषस्य विश्वमाचारमध्ये वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान्नं मृत इह भवति अन्यः पन्था विद्यते हनाय प्रजापतिश्शर्तगर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरेत्येनां पदमिच्छन्ति वेदसः यो देवेभ्यः दवति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याख्यम् इष्टं मनुष्याणाम् मनुष्याणाम् अर्घं मनुष्याणाम् नक्षत्रो रावणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं दिगादु वेषजं तन्नो अस्तुभ्यपते सन्ततुष्पदे ॐ शान्ति शान्ति शान्तिः हे गुरुभ्यो नमः हरिः ओम् सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ओम् गणपति ओम जय गणपति ओम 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 गजमुख वरदा गणपति ओम गजमुख गणपति ओम गणपति ओम जय गणपति ओम गणपति ओम जय गणपति ओम मूषिक वाहन गजानन मूषिक
गजानन मोदकहस्ता गजानन परम निरंजन गजानन पाद नमस्ते गजानन साई पाद नमस्ते गजानन गणपति ओम जय गणपति साक्षात् परब्रह्म साई गुरुवंदना सत्य साई साक्षात् परब्रह्म साई गुरुवंदना सत्य साई गुरुपथरंजन गुरु परमेश गुरु ब्रह्मा गुरु विष्णु महेश गुरु साई पति पुरीसा शरण नमोस्तुते साई महेश शरण नमोस्तुते साई महेश साक्षात् परब्रह्म साई गुरुवंदना सत्य साई गुरुपदरंजन गुरु परमेशा गुरु ब्रह्मा गुरु विष्णु महेशा गुरु साई पति पुरीसा शरण नमोस्तुते साई महेशा शरण नमोस्तुते साई महेशा परब्रह्म साई गुरुवंदना सत्य साई त्रिपुर सुंदरी माँ अम्ब दया सागरी माँ त्रिपुर सुंदरी माँ अम्ब दया सागरी माँ सुंदर वदनी माँ अम्ब सुगन मनोहरी माँ जग जननी माँ अम्ब जगदोधारिणी माँ वासिनी माँ अम्ब पाप विमोचनी माँ मुखपर्ति निवासिनी माँ अम्ब
अंबदया सागरी श्री रघुनंदन दशरथ नंदन श्री रघुनंदन दशरथ नंदन भद्राधीशर राम
कृष्ण प्रभु तू जय राम राम कृष्ण प्रभु तू जय राम हरे कृष्ण प्रभु तू
సమస్తలోకా సుఖినో భవంతు సమస్తలోకా